ஸ்ரீ குருபியோ நமக. அனைவருக்கும் நமஸ்காரம். சிறியவர் முதல் பெரியவர் வரை சொல்வதற்கு எளிமையான பலன் தரும் நித்திய பாராயண ஸ்லோகங்கள். கராக்ரே வசதே லக்ஷ்மி கரமத்யே சரஸ்வதி கரமூலே ஸ்திதா கௌரி பிரபாதே கரதர்ஷனம் சமுத்திர வசனே தேவி பர்வதஸ்தன மண்டலே விஷ்ணு பத்னி நமஸ்துப்யம் பாதஸ்பர்ஷம் க்ஷமஸ்வ மே. அகல்யா திரௌபதி சீதா தாரா மண்டோதரி ததா பஞ்சகன்யா ஸ்மரேன் நித்யம் மகாபாதகநாசனம். புண்ணியஸ்லோகோ நளோ ராஜோ புண்ணியஸ்லோகோ யுதிஷ்டிரக புண்ணியஸ்லோகோ ச வைதேஹி புண்ணியஸ்லோகோ ஜனார்தனக. கார்கோடகஸ்ய நாகஸ்ய தமயந்த்யா நளஸ்ய ச ரிதுபர்ணஸ்ய ராஜர்ஷேः கீர்த்தனம் கலிநாசனம். அஸ்வத்தாமா பலிர்வ்யாசோ ஹனுமாம்ச விபீஷணः கிருபः பரசுராமश्च சப்தைதே சிரஞ்சீவினः. அதிக்ரூர மகாகாய கல்பாந்ததஹனோபம பைரவாய நமஸ்துப்யம் அனுஜ்ஞாம் தாதுமர்ஹசி. கங்கே ச யமுனே சைவ கோதாவரி சரஸ்வதி நர்மதே சிந்து காவேரி ஜலேஸ்மின் சந்நிதிம் குரு. கங்கா கங்கேதி யோ ப்ரூயாத் யோஜனானாம் சதைரபி முச்யதே சர்வ பாபேப்யோ விஷ்ணுலோகம் ச கச்சதி. சௌரமண்டல மத்யஸ்தம் சாம்பம் சம்சார பேஷஜம் நீலக்ரீவம் விரூபாக்ஷம் நமாமி சிவமவ்யயம். சுக்லாம்பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் த்யாயேத் சர்வ விக்னோபசாந்தயே. வக்ரதுண்ட மகாகாய சூரியகோட்டி சமப்ரப நிர்விக்னம் குரு மே தேவ சர்வகார்யேஷு சர்வதா. அகஜானன பத்மார்க்கம் கஜானன மஹர்நிஷம் அநேகதந்தம் பக்தானாம் ஏகதந்தமுபாஸ்மஹே. உமா கோமளஹஸ்தாப்ஜ சம்பாவிதலலாட்டிகம் ஹிரண்யகுண்டலம் வந்தே குமாரம் புஷ்கரஸ்ரஜம். குருர் பிரம்ம குருர் விஷ்ணுர் குருர் தேவோ மகேஸ்வரக குரு சாக்ஷாத் பரபிரம்ம தஸ்மை ஸ்ரீ குரவே நமக. குரவே சர்வலோகானாம் பிஷஜே பவரோகிணாம் நிதயே சர்வவித்யானாம் தக்ஷிணாமூர்த்தயே நமக. ஸ்ருதிஸ்மிருதிபுராணானாம் ஆலயம் கருணாலயம் நமாமி பகவத்பாதம் சங்கரம் லோகசங்கரம். நந்திகேஷ மகாபாக சிவத்யான பராயணா கௌரி சங்கர சேவார்த்தம் அனுஜ்ஞாம் தாத்துமர்ஹசி. ஓம்காரம் பிந்து சம்யுக்தம் நித்யம் தியாயந்தி யோகினக காமதம் மோக்ஷதம் சைவ ஓம்காராய நமோ நமக. அன்யதா சரணம் நாஸ்தி த்வமேவ சரணம் மம தஸ்மாத் காருண்ய பாவேன ரக்ஷஸ்வ பரமேஸ்வர. வாகர்த்தாவிவ சம்ப்ருக்தௌ வாகர்த்த பிரதிபத்தயே ஜகதः பிதரௌ வந்தே பார்வதி பரமேஸ்வரௌ. சிருஷ்டிஸ்திதி விநாசானாம் சக்திபூதே சனாதனி குணாஸ்ரயே குணமயி நாராயணி நமோஸ்துதே. சர்வமங்களமாங்கல்யே சிவே சர்வார்த்த சாதிகே சரண்யே த்ரயம்பகே தேவி நாராயணி நமோஸ்துதே. நமஸ்தேஸ்து மகாமாயே ஸ்ரீபீഠே சுரபூஜிதே சங்கச்சக்ரகதாஹஸ்தே மகாலக்ஷ்மி நமோஸ்துதே. யா தேவி சர்வபூதேஷு லக்ஷ்மீ ரூபேண சம்ஸ்திதா நமஸ்தஸ்யை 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 நமோ நமः. சரஸ்வதி நமஸ்துப்யம் வரதே காமரூபிணி வித்யாரம்பம் கரிஷ்யாமி சித்திர்பவது மே சதா. அன்னபூர்ணே சதா பூர்ணே சங்கர பிராணவல்லபே ஞான வைராக்ய சித்தியர்த்தம் பிக்ஷாம் தேஹி ச பார்வதி. ஆதித்யாய ச சோமாய மங்களாய புதாய ச குரு சுக்ர சனிभ्यश्च ராகவே கேதவே நமः. நீலகண்டபதாம்போஜ பரிஸ்புரிதமானசா शम्भो सेवा फलं देहि चण्डेश्वर नमोऽस्तु ते. बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणाद् भवेत्। लोकवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वतीहृदयानन्दं शास्तारं प्रणमाम्यहम्। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः। जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशु आदित्याय नमो नमः। नमामि नारायणपादपङ्कजं करोमि नारायणपूजनं सदा। वदामि नारायण नाम निर्मलं स्मरामि नारायणतत्त्वमव्ययम्। विना वेङ्कटेशं ननातो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। श्रियः कान्ताय कल्याणनिधये निधयेर्तिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय वृक्षराजाय ते नमः। यन्मूले सर्वतीर्थानि यन्मध्ये सर्वदेवताः यदग्रे सर्ववेदाश्च तुलसी त्वां नमाम्यहम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। वनमाली गदेशार्ङ्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। यथैदांसि समिद्धोऽग्निर्भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे। हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे। हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे। मङ्गलस्तोत्रम्। नमस्ते गणेशाय विघ्नेश्वराय नमस्ते वरेण्याय देवाय तस्मै नमस्ते गजेशाय गौरीसुताय नमस्तेऽस्तु कल्याणमूर्ताय तुभ्यम्। नमस्ते शरण्ये शिवे सानुकम्पे नमस्ते जगद्व्यापिके विश्वरूपे नमस्ते जगद्वन्द्यपादारविन्दे नमस्ते जगत्तारिणि त्राहि दुर्गे। अनाथस्य दीनस्य तृष्णातुरस्य भयार्तस्य भीतस्य बद्धस्य जन्तोः त्वमेका गतिर्देवि निस्तारकर्त्रि नमस्ते जगत्तारिणि त्राहि दुर्गे। नमस्ते नमस्ते समस्ताश्रयाय नमस्ते नमस्ते नमल्लोकबन्धो नमस्ते नमस्ते जगद्देशिकाय नमस्ते नमस्ते नमः शङ्कराय। नमः सच्चिदानन्दरूपाय तस्मै नमो देवदेवाय रामाय तुभ्यं नमो जानकी जीवितेशाय तुभ्यं नमः पुण्डरीकाय दाक्षाय तुभ्यं। जय स्कन्दकृपा सिन्धो जय स्वामिन् जगत्प्रभो। जय सम्मोहनाकार जय भक्तशिवङ्कर। जय प्रणवतत्त्वज्ञ जय ब्रह्मगुरो गुह। जय सच्चित्सुखाकार जय वल्ली मनोहर। जयतु जयतु नित्यं शङ्कराचार्यवर्यो। जयतु जयतु तस्याचस्तवैतद्विद्यानवतया। जयतु जयतु लोके तश्चरित्रं पवित्रं। जयतु जयतु भक्तिस्ततपदाब्जै जनानां। जयतु जयतु वर्षं भारतं पूरितन्त्रं। जयतु जयतु चातुर्वर्ण्यमस्य स्वभूतं। जयतु जयतु धर्मोऽस्पौरुषेयोक्तिगम्यो। जयतु जयतु नित्यं धर्मनित्येषु लक्ष्मी। जयतु जयतु नित्यं धर्मनित्येषु लक्ष्मी। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। कृष्णार्पणमस्तु।